Bhagavad Gita chapter 5 text 11. कायेन कायेन मनसा मनसा कायेन मनसा कायेन मनसा बुद्धया बुद्धया कायेन मनसा बुद्धया कायेन मनसा बुद्धया कायेन मनसा बुद्धया केवलैर् केवलैर् इन्द्रियैर् इन्द्रियैर् केवलैरिन्द्रियैर् केवलैरिन्द्रियैर् अपि अपि केवलैरिन्द्रियैरपि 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 कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः योगिनः कर्म कर्म योगिनः कर्म योगिनः कर्म कुर्वन्ति कुर्वन्ति कर्म कुर्वन्ति कर्म कुर्वन्ति योगिनः कर्म कुर्वन्ति योगिनः कर्म कुर्वन्ति योगिनः कर्म कुर्वन्ति संगम संगम त्यक्त्वात्म त्यक्त्वात्म संगम त्यक्त्वात्म संगम त्यक्त्वात्म शुद्धये शुद्धये संगम त्यक्त्वात्म शुद्धये संगम त्यक्त्वात्म शुद्धये संगम त्यक्त्वात्म शुद्धये योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्म शुद्धये योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्म शुद्धये योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्म शुद्धये कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्म शुद्धये कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्म शुद्धये कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगम त्यक्त्वात्म शुद्धये। हरे कृष्ण।